प्यारे भक्तों, आज हम आपको महाबली हनुमान जी का एक ऐसा दिव्य मंत्र सुनाने वाले हैं जिस मंत्र का जाप जिस व्यक्ति ने भी किया है उसके जीवन में दुख पीड़ा, अकारण ही आने वाले संकट एवं धन की कमी, ऐसे कोई भी दुख व्यक्ति के जीवन में कभी नहीं आए हैं। प्यारे भक्तों, इस मंत्र का जो भी व्यक्ति 108 बार नियमित रूप से जप करता है वह हमेशा खुश रहता है। आपकी मनोकामना इस मंत्र के द्वारा पूरी हो सकती है। बस आपको इस मंत्र को पूर्ण श्रद्धा के साथ 108 बार जाप करना है। किंतु यदि आप इस मंत्र को जप करने में असमर्थ हैं तो 108 बार इस मंत्र को आपको सुनना है। यह वीडियो आज जिस किसी को भी मिला है, संकट मोचन हनुमान उन सभी के दुखों को अपने साथ सदा के लिए लेकर जाएंगे। बस इस मंत्र को आपको बीच में नहीं छोड़ना। इस वीडियो को आपको पूरा देखना है ताकि आप पर इस मंत्र के द्वारा होने वाला चमत्कार हो सके। तो चलिए इस मंत्र की शुरुआत करते हैं। संकटानि सर्वाणि तु सहाये निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसंकटहरो हरि। संकटानि सर्वाणि तु सहाये निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसंकटहरो हरि। संकटानि सर्वाणि तु सहाये निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसंकटहरो हरि। संकटानि सर्वाणि तु सहाये निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसंकटहरो हरि। संकटानि सर्वाणि तु सहाये निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसंकटहरो हरि। संकटानि सर्वाणि तु सहाये निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसंकटहरो हरि। संकटानि सर्वाणि तु सहाये निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसंकटहरो हरि। संकटानि सर्वाणि तु सहाये निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसंकटहरो हरि। संकटानि सर्वाणि तु सहाये निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसंकटहरो हरि। संकटानि सर्वाणि तु सहाये निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसंकटहरो हरि। संकटानि सर्वाणि तु सहाये निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसंकटहरो हरि। संकटानि सर्वाणि तु सहाये निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसंकटहरो हरि। संकटानि सर्वाणि तु सहाये निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसंकटहरो हरि। संकटानि सर्वाणि तु सहाये निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसंकटहरो हरि। संकटानि सर्वाणि तु सहाये निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसंकटहरो हरि। संकटानि सर्वाणि तु
सहाये निगृह्णताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन निगृह्णाताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन निगृह्णाताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन निगृह्णाताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन निगृह्णाताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन निगृह्णाताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन निगृह्णाताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन निगृह्णाताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन निगृह्णाताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन निगृह्णाताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन निगृह्णाताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन निगृह्णाताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन निगृह्णाताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन निगृह्णाताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन निगृह्णाताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन निगृह्णाताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन निगृह्णाताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन निगृह्णाताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन निगृह्णाताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन निगृह्णाताम्
शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्यग्रन्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्यग्रन्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्यग्रन्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्यग्रन्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्यग्रन्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्यग्रन्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्यग्रन्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्यग्रन्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्यग्रन्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्यग्रन्ताम् शान्तिं मे प्रददातु त्वां
सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि
संकटानि सर्वाणि तु सहायेन्निह ग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि संकटानि सर्वाणि तु सहायेन्निगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि संकटानि सर्वाणि तु सहायेन्निह ग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि संकटानि सर्वाणि तु सहायेन्निगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि संकटानि सर्वाणि तु सहायेन्निह ग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि संकटानि सर्वाणि तु सहायेन्निगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि संकटानि सर्वाणि तु सहायेन्निह ग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि संकटानि सर्वाणि तु सहायेन्निगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि संकटानि सर्वाणि तु सहायेन्निह ग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि संकटानि सर्वाणि तु सहायेन्निगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि संकटानि सर्वाणि तु सहायेन्निह ग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि संकटानि सर्वाणि तु सहायेन्निगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि संकटानि सर्वाणि तु सहायेन्निह ग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि संकटानि सर्वाणि तु सहायेन्निगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि संकटानि सर्वाणि तु सहायेन्निह ग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि संकटानि सर्वाणि तु सहायेन्निगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि संकटानि सर्वाणि तु सहायेन्निह ग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि संकटानि सर्वाणि तु सहायेन्निगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि संकटानि सर्वाणि तु सहायेन्निह ग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि संकटानि सर्वाणि तु
सहाये निगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहाये निगृह्णान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहाये निगृह्णान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहाये निगृह्णान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहाये निगृह्णान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहाये निगृह्णान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहाये निगृह्णान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहाये निगृह्णान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहाये निगृह्णान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहाये निगृह्णान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहाये निगृह्णान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहाये निगृह्णान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहाये निगृह्णान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहाये निगृह्णान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहाये निगृह्णान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहाये निगृह्णान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहाये निगृह्णान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहाये निगृह्णान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहाये निगृह्णान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहाये निगृह्णान्ताम्
शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु साहाय्येन्निगृह्णान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु साहाय्येन्निगृह्णान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु साहाय्येन्निगृह्णान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु साहाय्येन्निगृह्णान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु साहाय्येन्निगृह्णान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु साहाय्येन्निगृह्णान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु साहाय्येन्निगृह्णान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु साहाय्येन्निगृह्णान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु साहाय्येन्निगृह्णान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु साहाय्येन्निगृह्णान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु साहाय्येन्निगृह्णान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु साहाय्येन्निगृह्णान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु साहाय्येन्निगृह्णान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु साहाय्येन्निगृह्णान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु साहाय्येन्निगृह्णान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु साहाय्येन्निगृह्णान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु साहाय्येन्निगृह्णान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु साहाय्येन्निगृह्णान्तां शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु साहाय्येन्निगृह्णान्तां शान्तिं मे प्रददातु त्वां
सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेऽन्यग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेऽन्यग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेऽन्यग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेऽन्यग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेऽन्यग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेऽन्यग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेऽन्यग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेऽन्यग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेऽन्यग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेऽन्यग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि
संकटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। संकटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। संकटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। संकटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। संकटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। संकटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। संकटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। संकटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। संकटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। संकटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। संकटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। संकटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। संकटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। संकटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। संकटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। संकटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। संकटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। संकटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। संकटानि सर्वाणि तु सहायेऽन्यगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। संकटानि सर्वाणि तु
सहायेन्निह ग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निह ग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निह ग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निह ग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निह ग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निह ग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निह ग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निह ग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निह ग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्ताम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निह ग्रन्थाम् शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि सङ्कटानि सर्वाणि तु सहायेन्निगृहान्ताम्
शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु सहायेन्निहग्रन्ताम्। शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु सहायेन्निगृहान्ताम्। शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु सहायेन्निहग्रन्ताम्। शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु सहायेन्निगृहान्ताम्। शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु सहायेन्निहग्रन्ताम्। शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु सहायेन्निगृहान्ताम्। शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु सहायेन्निहग्रन्ताम्। शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु सहायेन्निगृहान्ताम्। शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु सहायेन्निहग्रन्ताम्। शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु सहायेन्निगृहान्ताम्। शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु सहायेन्निहग्रन्ताम्। शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु सहायेन्निगृहान्ताम्। शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु सहायेन्निहग्रन्ताम्। शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु सहायेन्निगृहान्ताम्। शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु सहायेन्निहग्रन्ताम्। शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु सहायेन्निगृहान्ताम्। शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु सहायेन्निहग्रन्ताम्। शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु सहायेन्निगृहान्ताम्। शान्तिं मे प्रददातु त्वां सर्वसङ्कटहरो हरि। सङ्कटानि सर्वाणि तु सहायेन्निहग्रन्ताम्। शान्तिं मे प्रददातु त्वां
सर्वसंकटहरो हरि।